तिष्ठन्तु भवन्तः। आं तर्हि कथं सन्ति भवन्तः? बहु सम्यक् स्मः भोः। सम्यक् एव स्मः, परन्तु अत्र किमर्थम् उपस्थिताः स्मः? भवन्तः विस्मृतवन्तः वा यत् कोरोना काले अस्माकं कति हानि जाता, तर्हि अधुना वयं विचारं कुर्मः। किम्? वयम् अधुना एकं कार्यानं निर्माणं करिष्यामः, स उड्डयितुमपि शक्यते। परन्तु अस्मिन् बहु परिश्रमः अस्ति, अथवा अधुना अहं लास् मध्ये अपि अस्मि, तथा च मम बहु समस्या अथवा स्ट्रेसः अपि अस्ति। इति कारणेन एतत् प्रोजेक्टं अनन्तरं करिष्यामः। एतादृशं भवतः इच्छा। अधुना अस्माकं मस्तिष्कः अपि शीतलः अभवत्, तथा अधुना अस्मान् प्रेरणायाः अपि आवश्यकता अस्ति। किं प्रेरणायाः विषये? अहम् एकवारम् अशृण्वं यत् भगवद्गीता प्रेरणायाः विषये बहु प्रसिद्धा अस्ति। भगवद्गीता किं साधु भवितुम् इच्छति वा? परन्तु भगवद्गीता अस्ति किम्? भोः, भवन्तः भगवद्गीतायाः विषये न जानन्ति वा? किञ्चित् जानामि। अहम् उदाहरणसहितं वदामि। पश्यन्तु, वयं कदाचित् दूरवाणी स्वीकुर्मः, तदा तस्य सह एकं मेन्युवल् अपि प्राप्तं भवति, यस्मिन् लिखितम् अस्ति यत् दूरवाणीं कथं प्राचलनम् अथवा उपयोगं करणम् अस्ति। तादृशमेव भगवद्गीता अस्माकं जीवनस्य मेन्युवलः भवति। एतादृशं किमपि न भवति। किमपि वदति? जीवनस्य मेन्युवल् कथं भवितुं शक्यते? आं, परन्तु भवान् वदति चेत् द्रक्ष्यामि। अहमपि पश्यामि, यदि समयः प्राप्तः भविष्यति चेत् पठिष्यामि। अहं तु वदामि यत् पठनीयमेव भगवद्गीता, परन्तु भवताम् इच्छा, पठिष्यन्ति वा न पठिष्यन्ति? आं, तर्हि पुनर्मिलामः। हे रे अनिल महोदय, किञ्चित् तिष्ठन्तु। किं रे, किम् अभवत्? भोः, एतादृशं भगवद्गीता किमपि नास्ति। मां तु अनुभवति स्म यत् तेषां समीपे रूप्यकाणि न्यूनः अभवत्, इति कारणेन ते सन्यासः स्वीकर्तुम् इच्छन्ति। इति कारणेन ते भगवद्गीतायाः विषये वदन्। आम्, सत्यं वदसि। भगवद्गीतायाः उद्योगे किम् आवश्यकम् अस्ति? आवां तु घोटालायाः विषये एव वार्ता करणीया। जानन्ति वा, मामपि लण्डन् नगरस्य एक स्वकीयस्य फ्लाटः बङ्गलो स्वीकृतवान्। यदि अत्र किमपि घोटाला अस्ति, करणीयमस्ति, तर्हि तत्रैव गत्वा निवसामि। चलतु अधुना पाठ्यं किञ्चित् पाठं करोतु। चलतु। अंबानी महोदयस्य गृहे। बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनाजितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। अर्थात् यः मनुष्यः स्वमनं विजयं प्राप्तवान्, कृते मनः सर्वश्रेष्ठः मित्रः अस्ति, परन्तु यः मनुष्यः स्वमनं विजयं न प्राप्तवान् अथवा असमर्थः अस्ति, कृते मनः शत्रुः अस्ति भविष्यति एव। ओहो, एतादृशी अस्ति भगवद्गीता। एतस्य समक्षे तर्हि मम रिलयन्स् उद्योगः, मम रूप्यकाणि किमपि नास्ति। सम्पूर्णविश्वस्य ज्ञानकरी अत्रैव स्थापिता अस्ति। सम्पूर्णविश्वस्य कृते तर्हि प्रेरणायाः स्रोतः एव अस्ति भगवद्गीता। बहु सम्यक् कृतवान् रतन् महोदयः, मां भगवद्गीतायाः विषये उक्तवान्। बहु सम्यक् अस्ति भगवद्गीता। अडानी महोदयस्य गृहे। सहजः कर्म कौन्तेय सदोषमपि न त्यजेत्, सर्वान् ब्रह्माहि दोषेण धुएनाग्निर्भावता। प्रत्येक उद्योग प्रयास किसी न किसी दोष से आवृत होता है, जिस प्रकार अग्नि धुएं से आवृत रहती है। अतः एव
हे कुंती पुत्र, मनुष्य को चाहिए कि स्वभाव से उत्पन्न कर्म को भूले ही वह भले ही वह दोषपूर्ण क्यों ना हो, कभी त्यागे नहीं। भगवद्गीता पठनेन मम एतादृशम् अनुभवति यत् मम शरीरस्य गात्राणि ऊर्जामया तथा नीलोत्पलेन कोऽपि तु अस्मान् उपदेशः ददाति। मम मनः विभिन्नरूपेण शान्तः भवति। एतादृशी पुस्तकम् अहं जीवनपर्यन्तं न पठितुं हरे कृष्ण। धन्यवादः रतन महोदय। 3 वर्षानन्तरं महोदय किम् अभवत्? अहं बहु लास् मध्ये अस्मि, मां बहु घोटाला अभवत्। अहमपि एतादृशमेव भवति भोः, किं करोमि? तिष्ठन्तु। किं भो, कथमस्ति भवान्? अहं सम्यक् अस्मि। कथं प्रचलति तव उद्योगः? बहु सम्यक्। गीतायाः किमपि उपदेशेन किमपि सम्यक् भवति वा? आं बहु सम्यक्। आगच्छन्तु भोः टाटा महोदयः। कथमस्ति भवान्? सम्यक् अस्मि अहं। भवन्तः कथं सन्ति? बहु सम्यक् स्मः भोः वयं। धन्यवादः भोः। किमर्थं भोः? भोः विस्मृतवान् वा? किं? 3 वर्षात् पूर्वं भवान् मां भगवद्गीतायाः विषये उक्तवान् खलु? आमामाम् उक्तवान् तु अहं। तेन सहायेन अहं मम उद्योगे बहु समृद्धिः जातं, बहु वृद्धिः जातं। अधुना तर्हि अहं जियो अपि लाञ्च् करिष्यामि। बहु हार्दाः शुभाशयाः मुकेश महोदयः। धन्यवादः। आमां मम अपि भगवद्गीतायाः उपदेशेन बहु सम्यक् प्रचलति। भवान् अपि बहु हार्दाः शुभाशयाः महोदय। किं विजयमाल्य महोदयः, भवान् बहु चिन्तायां दृश्यन्ते, किमपि समस्या अस्ति वा? किं भोः, किं वदामि, अहं तु पूर्णतः कङ्गालः अभवम्। अधुना अहं विजयमाल्या नास्मि, अधुना अहं विजयदिवाल्या अस्मि। किं करोमि किमपि। आं, तर्हि किमपि आवश्यकमस्ति वा? नास्ति भोः। अधुना अहं मम आश्रयदाता लण्डने स्वकीयस्य बङ्गलो स्वीकृतवान्, तत्रैव गत्वा निवसिष्यामि। एतादृशं भवतः इच्छा। किं भवान् अनिल महोदय, भवान् अपि बहु चिन्तायां दृश्यन्ते। एतादृशं प्रतीतः भवति यत् भवान् अपि किमपि तु चिन्ता अस्ति। आं, मम अपि विजयमाल्या सदृशं किमपि अस्ति, परन्तु अहं भारते एव निवसामि। मामपि भगवद्गीतायाः पठनीयमासीत्। आं, तर्हि भवान् भगवद्गीतां न पठितवान् इति कारणेन तु भवान् अपि पठितवान् न? मामपि बहु पश्चात्तापः अभवत्, परन्तु भगवद्गीतायामिति विशिष्टः किमर्थम्? एतादृशं बहु पुस्तकानि सन्ति भोः। ये अस्माकं विश्वे बहु पुस्तकानि सन्ति, परन्तु पुस्तकानि बहु अधिकपुस्तकानि मनुष्यरचितः अस्ति। आं, तथा च भगवद्गीता अस्माकं मनुष्याणां पालनकर्ता अखिलब्रह्माण्डनायक श्रीविष्णोः अवतार श्रीवासुदेवकृष्णरचितः अस्ति, यस्मिन् ते अर्जुनस्य माध्यमेन सम्पूर्णविश्वम् उपदेशः दत्तवान् यत् अस्मान् जीवने किं करणीयं, कथं करणीयम्, अथवा असम्यक् करणीयं वा सम्यक् करणीयम्, एतादृशं सर्वं वार्ता ते अर्जुनस्य माध्यमेन सम्पूर्णविश्वम् उपदेशः दत्तवान्। तथा तेषाम् एषा वार्ता मानव इतिहासस्य सर्वश्रेष्ठः दार्शनिक तथा धार्मिक वार्तासु एकमस्ति। तथा भगवद्गीतायाः अपरं नाम गीतोपनिषदपि अस्ति। धन्यवादः महोदय। आं, तर्हि अधुना मया भवान् भगवद्गीतायाः पुस्तकं सप्रेम भेटः। धन्यवादः महोदय। अनिल महोदय, भवान् अपि मया भगवद्गीतायाः पुस्तकम् अधुना तु पठन्तु एव। अधुना पठिष्यामः। आं, तर्हि केवलम् अस्मानेव न यूयं तथा सर्वानपि भगवद्गीता पठनीयं। सम्पूर्णविश्वे एतादृशं कोऽपि समस्या नास्ति यस्य समाधानः भगवद्गीतायां नास्ति।
आं तर्हि जागरूकाः भवन्तु, भगवद्गीतां पठन्तु। धन्यवादः। जय भारत, जय भारत। बहु सम्यक् नाटकं कृतवान्। अधुना अहं परीक्षित महोदयं निवेदयामि स्वभाषणेन अस्य कार्यक्रमस्य नमस्सभायै साध्यक्षायै परमादरणीयाः सम्माननीयाः मुख्यातिथयः अस्माकं गुरुचरणाः तथा च प्रियमित्राः प्रणमामि। अद्य स्वातन्त्र्यदिवोत्सवस्य सर्वेभ्यः हार्दाः शुभकामनाः। अद्य अहं भाषा उपरि किञ्चित् वदामि, यदि त्रुटिर्भवति तर्हि क्षमस्व। सर्वे जनाः जानन्ति एव भाषा किम् अस्ति। या भाष्यते सा भाषा। अस्माकम् आर्यावर्ते बहु विभिन्नप्रकारस्य भाषाः प्रचलन्ति। भाषा एकम् अस्माकं माध्यममस्ति। एतेन वयम् अस्माकं किमपि वार्ता व्यक्तं कर्तुं शक्नुमः। यथा वयं प्रतिदिनं वार्तालापं कुर्मः, तदपि भाषामाध्यमेन। अधुना अहं भाषणं ददामि, तदपि भाषामाध्यमेन। एतस्यापि एकम् उदाहरणमपि अस्ति। यदा कविकुलगुरु कालिदासविश्वमहाविद्यालये एकं प्रयोजनम् आसीत्। तन्मध्ये किं ये ग्रन्थाः संस्कृतभाषायाम् अस्ति तान् सर्वान् हिन्दी, मराठी, आङ्ग्ल इत्यादि भाषायां परिवर्तनं कृतवन्तः। तथा च ये मराठीभाषायां सन्ति तानपि हिन्दी, मराठी, आङ्ग्लभाषायां परिवर्तनं कृतवन्तः। एतेन किं भवति? एतेन प्रथमं तु सर्वे जनाः समीपे वार्ता गच्छति, अस्माकं ग्रन्थेषु किं किं लिखितमस्ति पश्यन्तु। एतदपि भाषामाध्यमेन भवति। तस्मात् अहं वदामि, यदि वयम् अधिकाधिक विभिन्नभाषायाः ज्ञानं स्वीकुर्वन्ति चेत् वयमपि संस्कृत पुस्तकान् च ग्रन्थान् अन्यत् भाषायां परिवर्तनं कर्तुं शक्नुमः। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्। धन्यवादः अध्यक्षतः। बहु सम्यक् भाषाज्ञानं दत्तवान् अस्माकं कृते। अधुना अहं दीपकमहोदयं निवेदयामि, यत्नञ्च आगत्य स्वकीयगीतगायनेन अस्य कार्यक्रमस्य शोभां वर्धयन्तु। करतलध्वनिना नमस्सभायै साध्यक्षायै परमादरणीय सुरस्य सबोधा विश्वमनोज्ञा ललितारुद्या रमणीया अमृतवाणी संस्कृतभाषा अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना कविकोकिल वाल्मीकि विरचिता कविकोकिल वाल्मीकि विरचिता रामायण रमणीय कथा अतीव सरला मधुर मंजुला अतीव सरला मधुर मंजुला नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना व्यासविरचिता गणेशलिखिता व्यासविरचिता गणेशलिखिता महाभारते पुण्यकथा अमृतमधुरा कर्मदीपिका नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना कुरुक्षेत्र समरांगण गीता विश्ववंदिता भगवद्गीता अमृतमधुरा कर्मदीपिका नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना कविकुलगुरुनवरो नमेशजा रतो रघुकुमार कविता विक्रम शाकुंतल मालविका नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना जयतु भारतं जयतु संस्कृतं। धन्यवादः। ये देश महापुरुषों का है, ये देश गुणी विद्वानों का, ये देश साधुओं संतों का, ये देश वीर बलवानों का, ये देश वीर बलवानों का। अहम अधुना श्लोकं निवेदयामि। यत्पञ्च आगत्य स्वसमूहेन यत्पञ्च आगत्य स्वकीय नाटकेन अस्य कार्यक्रमस्य शोभां वर्धयन्तु। करतलध्वनिना सोत्साहेन स्वागतं कुर्वन्तु।
अग्रिमः नारायण शर्मा महोदय। शर्मा किसके? हे मास्टर, हे यो चलो तो शीघ्र वार्म अप करो तुम। सम्यक् करोतु। आं गुरु। आम्, अद्य वयं स्वकीयसंरक्षणं कथं कर्तुं शक्नुमः इति विषये पठामः। आं गुरु। चलतु सम्यक् भवतु। पश्यतु, यदि कोऽपि तव ग्रीवां हस्ते अलङ्करोति चेत् भवान् किं करिष्यति? किं करिष्यसि? गुरुरे एतादृश तत्तु पुरातनः अभवत्। अधुना भवन्तः ज्येष्ठो अभवत् खलु, नूनं नूतनं पाठयिष्यामि। आं गुरु। पश्यतु, आगच्छतु, भवान् ग्रीवां पश्यतु, तस्य हस्तम् एतादृशं कृत्वा अधः आनीय ततः स्थानीयम्। अवगतम्? आं गुरु। अवगतं वा? आं, चलतु प्रयासं करोतु। बहु सम्यक्। चलतु, अद्य तु कक्षा भवति। गुरुवर्यः यदा स्वकीयेन बृहद्मनुष्य गुरुवर्यः यदा स्वकीयेन यदा बृहद्मनुष्य आगतवान् तदा किं? तदा किं यत् अहं प्रथमं पाठितवान् तत् करणीयं, यदि तत् न भविष्यति अन्यत् करणीयम्। अवगतम्? अहं तु एकमेव करिष्यामि। कथं न भविष्यति? अहं तु बहु बलवानः अस्मि, सर्वं भविष्यति। आं, चलतु, अद्य तु कक्षा भवत्, अधुना श्वः आगच्छतु। गुरुवर्य अहम् अधुना किञ्चित् प्राक्टिसं कृत्वा गच्छामि। आमां, भवानपि करिष्यसि वा? मम मनः अपि अस्ति गुरुवर्यः, परन्तु मम गृहे किञ्चित् कार्यम् अस्ति। आमां, सर्वं जानामि अहं किं कार्यमस्ति। चलतु, गच्छतु, अधुना तु अवकाशः भवति खलु, गच्छतु। आं गुरुवर्य। एक कराटे मास्टर ने 2 शिष्यों को एक टेक्निक सिखाई, जिसमें से पहला शिष्य उसे अच्छे से सीख लिया और जान लिया, और दूसरे शिष्य ने उसे ताल दिया, लेकिन उस तालने का भुगतान जरूर होगा। हो मम मार्गं त्यजतु। अहं न त्यजामि। किमर्थं? शीघ्रं धनं ददातु। कथं दास्यामि? मम समीपे नास्ति, कथं दास्यामि? न ददाति वा? नास्ति। नौटङ्की करोति वा? न। स्वीकरोतु। किमर्थं न भवति? किं? दूरवाणी अत्र ददातु। आम्। वाह, दूरवाणी आगच्छति मम समीपे। कुत्र गच्छति? गृहे गच्छामि अहं। किमर्थं? कार्यमस्ति। बं किं करिष्यसि? किं कार्यमस्ति? अस्ति। किं कार्यमस्ति? बं किं करिष्यसि जानातु? अहं किम् सः गच्छतु, धनं ददातु। मम समीपे नास्ति धनं। पुत्रेणापि आनयतु, परन्तु मां ददातु। नास्ति, एतादृशम् अहं कदापि न करोमि। पुत्रेणापि चोरयित्वा आनयतु, मारयित्वा आनयतु। नास्ति नास्ति, अहं न जानामि। न स्वीकरोतु। इतोपि आवश्यकमस्ति नास्ति, इतोपि आवश्यकं नास्ति। इसीलिए गुरु के प्रति श्रद्धा और उनका आज्ञा पालन होना ही चाहिए। अधुना अहं नारायणशर्माणं निवेदयामि यत् पञ्चाङ्गस्य भाषणेन कार्यक्रमस्य समापयामि। नमस्सभायै साध्यक्षायै परमादरणीयाः सम्माननीयाः मुख्यातिथयः अस्माकं गुरुचरणाः तथा प्रियमित्राः नमामि। अद्य अहं परिसर उपरि भाषणं वदामि। यदि त्रुटिर्भवति तर्हि क्षमस्व। परिसरः नाम प्रकृति। अत्र भूमि, जलं, वायु, तेजः, आकाश च इति पञ्चभूतानि सन्ति। एतानि सर्वाणि अस्माकं जीवनस्य आधारभूतानि सन्ति। एतानि विहाय जीवितुं वयं न प्रभवामः। एतेषां निर्माणं मानवः न कृतवान्, तथापि स्वकीयद्रव्यम् इव एतेषाम् उपयोगं करोति।
अत्र भूमिः अस्माकं वासस्थानं, पर्वताः, नद्यं, वनानि, प्राणिनः विविध्य अत्र सन्ति। एते सर्वे अपि मानवस्य उपकाराय भवन्ति। पूर्वमानवाः प्रकृतिप्रियाः आसन्। ते वदन्ति अयं परिसरः अस्मान् रक्षति, अतः तस्य रक्षणम् अस्माकं कर्तव्यम् इति ते भावयन्ति स्म। परिसरः मलिनः भवति तर्हि जीवनं दुष्करं भवति इति ते जानन्ति स्म। परन्तु मानवाः भोगजीवने आगच्छति तदा परिसरसंरक्षणं विस्मृतवान्। बहुभिः कारणैः परिसरः मलिनः जायमानम् अस्ति। जलाशयमध्ये जलं न्यूनम् अभवत्, पृथिव्याः तापः अधिक जातः। यदि इदानीमपि वयं सम्यक् न भवामः तर्हि बहु अधिक परिसरः मलिनः भवति। धन्यवादः। जयतु भारतं, जयतु। अधुना अहं बङ्गधरमहोदयं निवेदयामि यत् मञ्चे आगत्य स्वकीयगीतगायनेन अस्य कार्यक्रमस्य गुहां वर्धयन्तु। करतलध्वनेन नमस्सभायै, साध्यक्षाय, परमादरणीयाः मुख्यातिथयः, अस्माकं श्रीगुरुचरणाः तथा च प्रियमित्राः अहं नमामि। यदि त्रुटिः भवति तर्हि क्षमस्व। अद्य अहं संस्कृतभाषामध्ये गीतं वदामि। मनसा सततं स्मरणीयं, वचसा सततं वदनीयं, लोकहितं मम करणीयं, लोकहितं मम करणीयं। न भोगभवने रमणीयं, न च सुखशयने शयनीयम्, अहर्निशञ्जागरणीयं, लोकहितं मम करणीयं, लोकहितं मम करणीयं। न जातु दुःखं करणीयं, न च निजसौख्यं मननीयं। कार्यक्षेत्रे त्वरणीयं, लोकहितं मम करणीयं, लोकहितं मम करणीयं। दुःखसागरे तरणीयं, कष्टपर्वते चरणीयं, विपत्तिविपिने भ्रमणीयं, लोकहितं मम करणीयं, लोकहितं मम करणीयं। गहनारण्ये घनान्धकारे बन्धुजनाये स्थिता गह्वरे, तत्र मया सञ्चरणीयं, लोकहितं मम करणीयं, लोकहितं मम करणीयं, लोकहितं मम करणीयं। जयतु भारतं, जयतु संस्कृतं। धन्यवादः। बहु सम्यक् गीतः गतवान्। अधुना अहं नारायण उपाध्याय शर्माणं निवेदयामि यत् मञ्चे आगत्य स्वभाषणेन अस्य कार्यक्रमस्य शोभां वर्धयन्तु। नमस्सभाभ्यः सभापतिभ्यश्च। अद्य अहं स्वाध्यायस्य उपरि भाषणं वदामि। यदि त्रुटिः भवति तर्हि क्षमस्व। स्वाध्यायान्मा प्रमदः इति तैत्तिरीय उपनिषदे शिक्षावल्याम् उल्लेखः अस्ति। सर्वेषां मानवानां
जीवने महत्त्वपूर्णेषु कार्येषु किम् अस्ति? स्वाध्यायः, अध्ययनः, ज्ञानस्य वा उत्कृष्टं स्थानं वर्तते। अतः एव ज्ञानेन हीना पशुभिः समानाः। यस्य समीपे ज्ञानः नास्ति सः किम् अस्ति? सः मनुष्यः तु अस्ति एव, परन्तु सः मनुष्यरूपे अपि किम् अस्ति? पशुः अस्ति। अत्र एकः श्लोकमपि अस्ति, येषां न विद्या न तपो न दानं ज्ञानं न शीलं न गुणो धर्मः ते मृत्युलोके भूविभारभूताः मनुष्यरूपेण मृगाः चरन्ति। येषां समीपे विद्या नास्ति, दानः नास्ति, तपः नास्ति, ज्ञानः नास्ति, शीलं नास्ति, ते मनुष्यः तु अस्ति एव, परन्तु ते मृत्युलोके भारभूताः सन्ति। पश्यतु, यथा अस्माकं बुभुक्षितां शमयितुम् अन्नं पेक्षते, तथैव स्वाध्यायस्य ज्ञानस्य बुभुक्षां शमयितुं स्वाध्यायः आवश्यकता अस्ति। स्वाध्यायो नाम वाङ्मयं तप उच्यते। स्वाध्यायः यः अस्ति तम् अस्माकं वाङ्मयं तप कथ्यते। अत्रापि एकः श्लोकः अस्ति, अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायोऽभ्यासनं चैव वाङ्मयं तप उच्यते। एवं च प्रत्येकजनस्य वंशपरम्परातः वेदशाखायाः प्राप्तायाः गुरुमुख उच्चारणपूर्वकं अध्ययनं च भवति। गुरुमुखोच्चारणपूर्वकं प्रतिदिनं स्वाध्यायः आचरितव्यः। यदि वयम् एकः अध्यायस्य शतवारं यदि वयं सन्धा कुर्मः, नास्ति चेत् वल्ली कुर्मः, तथा च सहस्रवारः आवर्ति कुर्मः, तर्हि सः अध्यायः किं भविष्यति? अस्माकं जिह्वाग्रे च तिष्ठति। याज्ञवल्क्यमहर्षेः एकः वाक्यम् अस्ति, श्लोकः अस्ति एकः, गुणिता शतशो विद्या सहस्रावर्तिताः पुनः आगमिष्यति जिह्वाग्रे स्थानं निम्नमिवोदकम्। स्वाध्यायेनैव वेदशाखानां दुर्लभानां शास्त्राणां च संरक्षिताः कृतम् अस्ति। कृतं तु अस्ति एव, परन्तु अधुनापि करिष्यते च। भगवती श्रुतिः अपि कथ्यते, स्वाध्यायो ध्येतव्यः। यस्मिन् दिने ब्राह्मणः स्वाध्यायः नाचरति तस्मिन् क्षणे सः किं भविष्यति? ब्राह्मण्यात् हीयते। पुराणं न्यायमीमांसा धर्मशास्त्राङ्गविस्तराः वेदास्थानानि विद्यानां धर्मस्य च 14। इत्युक्ताः सर्वा विद्याः भारतदेशे गुरुकुलेषु अध्याप्याः कला च गुरुमुख अनुच्चारणपूर्वकेन अध्ययनेन स्वाध्यायेन अधुनापि भारतदेशे वेदाः संरक्षिताः सन्ति। अतः नित्यं स्वाध्यायः प्रतिदिनं करिष्यामः। अतएव उक्तशास्त्रेषु स्वाध्यायान् मा प्रमदः। अस्तु, धन्यवादः। जयतु भारतं, जयतु संस्कृतम्। भारत के गौरव गाथा बार बार दोहरानी है। सारा भारत देश हमारा, हम सब हिंदुस्तानी है, हम सब हिंदुस्तानी है। बहु सम्यक् प्रस्तुतिः प्रदत्ता मम मित्रेण। बहु अस्माकं कृते बहु एतत् स्वाध्यायस्य उपरि बहु सम्यक् अस्ति अस्माकं कृते ज्ञानम् एतत् रमणीयम्। अतः अहम् आशिषमहोदयं निवेदयामि यत् मञ्चे आगत्य स्वकीयगीतेन अस्य कार्यक्रमस्य शोभां वर्धयन्तु। करतलध्वनिना प्रोत्साहं
सभायै साध्यक्षायै परमादरणीयाः मुख्यातिथयः अस्माकं श्रीगुरुचरणाः तथा च प्रियमित्राः नमामि। सौराष्ट्रदेशे विदसे तिरन्ये ज्योतिर्मयं चन्द्रकलावसन्तं भक्तिप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। शैल्यसङ्गे विबुधातिसङ्गे तुलाद्रिसङ्गेऽपि मुदा वसन्तं तमर्जुनं मुल्लिकापूर्वमेकम्। धन्यवाद।